तस्मात् सक्षोषनुधा आपो शरीराजनः मुग्गुर में चलतो ओम संचमेन यस्मेव इंचमे नगानस्मे कामस्मे सोमरसच्मे भद्रंचमे श्रेयश्चमे विश्वश्चमे सच्चमे भजश्चमे ध्रुवनंचमे हिंदाचमे दत्ताचमे क्षरश्चमे धनश्चमे संचमे नच्चमे संविच्चमे ज्ञाप्रंचमे सोश्चमे रसश्चमे श्रीरंचमे लयश्चमे अर्धंचमे वर्धंचमे एक्ष्मंचमे नानेश्चमे जीवातुश्चमे दीर्घायुतंचमे हृदंचमे भयंचमे सुखिंचमे श्रीरंचमे सुशाचमे सुधरंचमे श्री भानुकुमार स्वामी नमः शुद्धाधिक स्नान स्वरूपयामि ओ पुष्पं निस्पन्ति वस्त्रं अभिवस्त्राः सुसनानशाल धेनो श्रिया पूजनाः अभिसंगमत्व वीरान्य पश्चिमोत्तमनो देवसोनाः ओम श्री भानुकुमार स्वामी नमः वस्त्रं समर्पयामि मल्ला पुष्पं निस्पन्ति यज्ञक दिगंबरं पवित्रं वचामि साजं पुरस्तादो आयुष विद्यमदं सुप्रं यज्ञ विद्यमदं सुदेजः ओम श्री भानुकुमार स्वामी नमः यज्ञक समर्पयामि मल्ला पुष्पं निस्पन्ति गंधद्वारांतर वृषान्तपुष्टानि दर्शनीये ओम श्री भानुकुमार स्वामी नमः गंधार्थ पुष्पं समर्पयामि मल्ला पुष्पं निस्पन्ति अक्षराणि द्रव्येण अक्षराणि निमिषं निस्पन्ति अक्षराणि द्रव्येण शारीरं दण्डनां स्वाहं अवदं स्तने यादेव प्रेक्टर गंधपुष्पान् अक्षराणि स्पर्पयामि पुष्पान् अर्चितुलो पेट्टुकोंడి लोकान् पुष्पं वेदान् पुष्पवान् प्रजावान् पुष्पवान् भवति एवं वेदान् लोकान् आयतनं वेदान् आयतनवान् भवति इति पुष्पं समर्पयामि ध्रुवाक्षर पुष्पाक्षरे पूजयामि राम रामायण అంటూ గాని లేదా స్వామివారి మనసులో ధ్యానించుకుంటూ గాని ఓం ఓం అంటూ గాని చేస్తూ ఉండండి స్వామివారి యొక్క పూజ మధ్యలో మాట్లాడవద్దు చక్కగా శ్రద్ధగా ఈ స్వామివారికి పూజి हरि ओम मारुति नमः ओम पादौ पूजयामि सुग्रीव शरणं गुल्फो पूजयामि अंगदमित्राय नमः जिंघे पूजयामि रामदासाय नमः गुरु पूजयामि अक्षज्ञाय नमः कटिं पूजयामि लंकादहनाय नमः बालं पूजयामि संजीवनकर्ते नमः स्कंदौ पूजयामि सौमित्रि प्राणदात्रे नमः वक्षस्थलं पूजयामि कुंटिसिघंटाय नमः कंठं पूजयामि रामाभिषेकाय नमः हस्तौ पूजयामि मंत्रहित रामायणाय नमः वक्त्रं पूजयामि